भवद्भ्यः गणतन्त्रदिवसः हार्दिका शुभकामना। मम नाम वर्षा रानी अस्ति। आदरणीय प्रधानाचार्य अध्यापकगण अतिथिगण मम प्रिय मित्रः च अद्य वयं गणतन्त्रदिवसः उत्साहेन सोत्साहेन मन्यन्ते समवेता स्म। अद्य वयं पञ्चविंशतिः गणतन्त्रदिवसः मन्यन्ति। गणतन्त्रदिवसः अस्माकं देशे महान् राष्ट्रियदिवसः अस्ति। प्रतिवर्षं जनवरी मासस्य षड्विंशतितारिकायाम् एषः दिवसः भारतीये मन्यते। 1950तमे वर्षे अस्मिन् दिवसे भारतराष्ट्रं गणतन्त्रमुद्घोषितं। तदिवसान् अयं राष्ट्रदिवसः गणतन्त्रदिवसः इति नाम्ना महती उल्लासेन मन्यते। इमं राष्ट्रोत्सवं दृष्टुं प्रातःकाले च जनाः इंडिया गेट समीपे एकत्रिताः भवन्ति। राजधान्यां वातावरणम् अति उत्साहपूर्ण भवन्ति। विद्यालयेषु राष्ट्रीयध्वजारोहणं भवन्ति। छात्राः अनेकान् कार्यक्रमान् सम्पादयन्ति। अन्येषु कार्यालयेषु अपि ध्वजारोहणं भवन्ति। अस्मिन् अवसरे वायुयानेभ्यः आकाशात् पुष्पवृष्टिर्भवति। एवं प्रतिवर्षम् अस्यां तिथौ समारोह आयोजनेन नागरिकस्य मनसि स्वराष्ट्रं प्रति कर्तव्यं भावना वर्धयति। अतः सर्वे नागरिकाः सोत्साहेन गणतन्त्रदिवसः मानयन्ति। धन्यं भारतवर्षं धन्यं पुण्यं भारतवर्षं पुण्यं यस्य संस्कृति तोषदायिनी पापनाशिनी पुण्यवाहिनी यत्र पुण्यदा गंगा याति सिंधु नर्मदा सदा विभाति सरस्वती च धन्या धन्या यमुना कृष्णा मन्या मन्या श्री नोमो यत्र च वेदं पुण्यं धन्यं भारतवर्षं धन्यं पुण्यं भारतवर्षं पुण्यं यत्र पर्वता रम्या रम्या ऋषियो मुनियो धन्या धन्या कैलाश श्री हिमराज श्री विंध्या सतपुड़ा हिमाद्रिशा अरावली पर्वतमाला च स्वर्ण सुमेरु हर्षकर्षि पुण्य पर्वते पुण्यम पुण्यम धन्यम भारतवर्षम धन्यम पुण्यम भारतवर्षम पुण्यम। जय हिंद जय भारत।